विश्वासनामाहं सारमभिवादिनि तद्य किञ्चित् भवद्भ्यो भवद्भिक्षु साङ्गणकाः ये सन्ति तेषां सुखार्थं किमपि दर्शयितुम् इच्छामि बहु अहं वृत्त्या पूर्वं साङ्गणकः साङ्गणकाभ्यां कम्प्यूटर् अधुनापि बहु किमपि उट्टङ्कनं करोमि साङ्गणककार्यं करोमि अभियान्त्रिककार्यं करोमि नूतननूतन तन्त्रांशान् साफ्ट्वेर् इति तन्त्रांशान् निर्मामि बहु कोदं यावत् तत्र सङ्गणकस्य अग्रे भवान् एवं सुखेन कथं स्यात् सुखेन यथा शरीरपीडा कुत्रापि न स्यात् कथम् उपवेष्टव्यं कथं सङ्गणकः सङ्गणकयन्त्रं प्रयोक्तव्यम् इति समस्या भवति अत्यन्तसाधारणा समस्या ममानुभवः प्राचीनकालादपि नाम विंशतिवर्षेभ्योऽपि अहं साङ्गणकप्रयोगं कुर्वन्नेव आसीत् अन्ततो गत्वा गतवर्षे वर्षद्वये वा किमपि मया अन्विष्टं तन्त्रं येन पृष्ठवेदना न भवति सुखेन होरान् यावत् सङ्गणकस्य अग्रे उपविश्य कार्यम् एकाग्रतया साधितुं शक्नुयाम् सः मार्गः इत्युक्ते आसनस्य विशेषः स्थानं वीक्षत्वम् अत्र अत्र एतत् मम सङ्गणकमस्ति मानिटर् द्वयमस्ति उत्पीठिका अस्ति एतत् सर्वं साधारणमस्ति परन्तु आसनस्य विषये भवद्भिः द्रष्टव्यं पूर्वमहम् एतादृशे आसने उपविशामि स्म तत्र दृश्यते खलु तादृशे आसने उपविशामि स्म अथवा आफीस् चेर् इति किमपि भवति तत् उपयुञ्जे स्म अपि च अस्याः उत्पीठिकायाः उच्चतां वर्धयित्वा स्थित्वा कार्यं करोमि स्म बहुकालं तु स्थातुं न शक्यते परन्तु स्थित्वा किञ्चित् कार्यं करोमि स्म अपि एव एतत् सर्वं कृतं परन्तु न नानेन मार्गेण मया निवृत्तिर्लब्धा बहुधा पीडा भवति स्म पृष्ठवेदना कदाचित् भवति स्म बहुकालं न स्थातुं शक्नोमि स्म असन्तुष्टः भवामि स्म अतः मया कश्चन उपायः अन्विष्यः स उपायः सर्वोत्तमः इति मम वीक्षत्वम् अत्र एका लघु उत्पीठिका तावदेव अस्य उपरि अहम् अस्मिन् पीठे अहम् उपविशामि अत्र किमपि एतत् शोषणवस्त्रमस्ति टवल् अस्ति तद् प्रसार्य तस्य उपरि उपविशामि ऋजु उपविशामि सुखासने उपविशामि ऋजु यथा मेरुदण्डं ऋजु स्यात् तथा उपविशामि एवं तावदेव एवं खलु उपविशामि मेरुदण्डं पश्यन्तु एवम् अस्ति एवम् उपविशामि अहम् एवम् उपविश्य सुखेन होरान् यावत् कार्ये निमग्नो भवितुं शक्नोमि अपि च अन्यानपि विशेषान् दर्शयितुम् इच्छामि अत्र दर्शकयन्त्राणां विशेषः अत्र द्वे दर्शकयन्त्रे स्तः मानिटर् द्वयं तत्र एल् इ डि मानिटर् अस्ति चेत् प्राचीनकाले सि आर् टि केथोड् रे ट्यूब् मानिटर् आसीत् तस्यापेक्षया एतत् एल् इ डि मानिटर् महते प्रयोजनाय अपि च मानिटर् द्वयम् अस्ति चेत् इतोपि बहु समीचीनं भवति यतोहि अत्र किमपि पश्यन् तत्र किमपि स्थापयित्वा किमपि अहं कर्तुं शक्नोमि नाम विण्डो स्विच्चिङ्ग् इति वदन्ति खलु गवाक्षपरिवर्तनं पुनः करणीयम् अनावश्यकं भवति एषः एकः अंशः अनेन अक्ष्णोः विश्रान्तिर्भवति श्रमो न भवति तावान् एवञ्च अत्र अपरः विशेषः एतद् उट्टङ्कनफलकं वीक्षत्वम् अत्र एवं छिन्नमिव अस्ति तत् कारणेनैव छिन्नम् अस्ति अस्य नाम कैनेसिस् फ्री स्टैल् टु इति एवं छिन्नमिव दृश्यते एतद् उट्टङ्कनफलकम्
तस्य किं प्रयोजनम् अस्माकं हस्तस्य यथा सुखं स्यात् तथा एतद् करोति यतोहि अस्माकं हस्तम् एवं फ्लाट् इति वदन्ति खलु तथा स्थापयितुं न स्वाभाविकम् एवं भवति अस्माकं अस्माकं हस्तः अस्माकं हस्तौ जनाः कोलाहलं कुर्वन्ति अहं सम्यक् न श्रोतुं शक्नोमि अथवा जनाः वदन्ति त्वं बहु अधिकं ध्वनिं चालयसि त्वं मम एकाग्रतां नाशयसि तथा न कुरु इति आक्षिपेयुः परिवारजनाः तदर्थम् एतदपि स्थापयितुम् उचितम् एतदपि बहु समीचीनमस्ति अनेन ध्वनिवर्धकः अपि मुखस्य समीपे स्थापयित्वा किमपि वक्तुं सरलरीत्या एवं सुखेन सङ्गणकस्य प्रयोगार्थं मम या उपायाः भवद्भ्योऽपि रोचेत भवतामपि प्रयोजनाय स्यात् इति प्रसारयन्नस्मि एतावत् यत्किञ्चित् मया उक्तं तत्सर्वं स्पष्टं कृतं वा न वा इति न जानामि पश्यामः नो चेत् कदाचित् भविष्ये पुनः वदेयम्